सान्द्रानन्दतनो हरे ननु पुरा दैवासुरे सङ्गरे त्वत्कृता अपि कर्मशेषवशतो एतेन याता गतिं तेषां भूतलजन्मनां दितिभुवां भारेण दूरार्दिता भूमिप्राप विरिञ्चमाश्रितपदं देवैः पुरैवागतैः हा हा दुर्जनभूरिभारमतितां पातो निधौ पातुकाम् एतां पालय हन्त मे विवशतां सम्पृच्छ देवानिमान् इत्यादि प्रचुरप्रलापविवशाम् आलोक्य दातामहीं देवानां वदनानि वीक्ष्य परितो दध्यौ भवन्तं हरे ऊचे जाम्बुजभूरमूणयिसुराः सत्यं धरित्र्या वचः अन्वस्या भवतां च रक्षणविधो दक्षो हि लक्ष्मीपतिः सर्वे सर्वपुरःसरा वयमितो गत्वा पयो वारिधिं नत्वा तं स्तुमहे जवात् इति ययुः साकं तवाकेतनं ते मुग्धानिलशालिदुग्धजलदेहे तीरं गता सङ्गताः यावत् त्वत्पदचिन्तनैकमनसः तावत् सपातो जबुः त्वद्वाचं हृदये निशम्य सकलान् आनन्दयन् ऊचिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तदाकर्ण्यतां जाने दीनदशामहं दिविशदां भूमेच्च भीमै नृपैः तक्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवावृष्णिकुले भवन्तु कलया देवाङ्गनाचावनो मत्सेवात्तमिति त्वदीयवचनं पाथो जबूरुचिवान् श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापितस्वान्तेष्वीश गतेषु तावककृपा पीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवत् सान्निध्यपुण्योत्तरे धन्यां देवकनन्दनामुदवहत् राजा सशूरात्मजः उद्वाहावसितौ ददीयसहजः कंसोत सम्मानयन् एतौ सूततया गतः पतिरथे व्योमोत्तया त्वद्गिरा अस्यास्त्वाम् अतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्द्रासात् स तु हन्तुम् अन्दिगगतां तन्वीं कृपाणीमदात् गृह्णानश्चुकुरेषु तां कलमतिः सौरेच्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतो तयातो गृहान् आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा तावत् त्वन्मनसैव नारदमुनिः प्रोचे च भोजेश्वरं यूयं नन्वसुरासुराश्च यदवो जानासि किं न प्रभो मायावी सहरिर्भवत्पदकृते भावी सुरप्रार्थनाद् इत्याकर्ण्ययदूनदूदुनदसौ सौरेच्च सूनो नहन् प्राप्ते शब्दमगर्भताम् अहिपदौ त्वत्प्रेरणान्मायया नीते माधव रोहिणीं त्वमपि भोः सच्चित्सुखैकात्मकः देवक्या जठरं विवेशितविभो संस्तूयमानः सुरैः सत्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे सत्वं कृष्ण विधूय रोगपटलीं भक्तिं परां देहि मे सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द